श्री गणेशाय नमः। ध्यानं वन्दे सिद्धिप्रदं देवं गणेशं प्रियपालकं विश्वगर्भं च विघ्नेशं अनादिं मङ्गलं विभुं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। हरिः ॐ। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतस्पृत्वात्यतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमा तो जायाश्च पुरुषः पादोस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदयत्पुरुषः पादोषेहा भवत्पुनः ततो विक्वं व्यक्रामत्सासनान्नशने अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अत्यर्चत पश्चात् भूमिमथो पुरः तस्मादज्ञात् सर्वभूतः संभृतं पृखदाज्यं पशुश्चाश्चक्रे वायव्यानारण्याग्राम्याश्च ये तस्मादज्ञात् सर्वभूतऋचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुस्तस्मादजायत तस्माद्दशवा अजायन्त ये केचोभयाद्दतः गावो हजज्ञिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिषयश्च ये यत्पुरुषं व्यददुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीद्बाहुराजन्यः कृतः ऊरुतदस्य यद्वैश्यः पदिभ्यां गुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशिष्णोर्द्योः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तोषासीदाज्यं ग्रीष्म इदमः शरद्भविः सप्तास्यासन् परिधयस्त्रिः सप्तशमिधः कृताः देवा यज्ञन्तन्वान अबध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथम न्यासन् ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः
सन्ति देवाः अदिभ्यः संभृताः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमे ते तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमदित्यवर्णं तमसः परस्तात् तमेव विदित्वा ते मृत्युमेति नान्यः पन्था विद्यते अनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवना निविश्वाजो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् जस्त्वेवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे श्रीशते लक्ष्मीशपत्न्यां बहोरात्रि पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निघाणमुमैखाण सर्वलोकं मैखाण हरिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतस्पृत्वात्यतिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो जदन्येनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोश्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदेत्पुरुषः पादोषेहा भवत्पुनः ततो विक्वं व्यक्रामत्सासनान्नशने अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्मादज्ञात् सर्वभूतः संभृतं पृखदाज्यं पशुश्चाश्चक्रे वायव्यानारण्याग्राम्याश्च जे तस्मादज्ञात् सर्वभूतरिचः सामानि जज्ञिरे छन्दागुंषि जज्ञिरे तस्माद्यजुस्तस्मादजायत तस्माद्दशवा अजायन्त जे केचोभयाद्दतः गावो हजज्ञिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिषयश्च ये यत्पुरुषं व्यददुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीद्बाहुराजन्यः कृतः ऊरुतदस्य यद्वैश्यः पदिभ्यां गुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशिष्णोर्द्योः समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन् पुरुषेण
क्षीणः विखादेवा जज्ञमतन्वत वसन्तोषाशीदाज्यं ग्रीष्म इदमः शरद्भविः सप्तास्यासन् परिधयस्त्रिः सप्तशमिधः कृताः देवा जज्ञन्तन्वान अबध्नन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथम न्यासन्न तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अदिभ्यः संभृतः पृथिव्यैरसास्य विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमे ते तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमदित्यवर्णन्तमसः परस्तात् तमेव विदित्वा ते मृत्युमेति नान्यः पन्था विद्यते अनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवना निविश्वाजो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् यस्त्वेवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे श्रीस्यते लक्ष्मीशपत्न्यां बहोरात्रि पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निघाणमुमैखाण सर्वलोकं मैखाण हरिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतस्पृत्वात्यतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो जदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोश्च विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदेत्पुरुषः पादोषेहा भवत्पुनः ततो विक्वं व्यक्रामत्सासनान्नशने अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्मादज्ञात् सर्वभूतः संभृतं पृखदाज्यम् पशुश्चाश्चक्रे वायव्यानारण्याग्राम्याश्च ये तस्मादज्ञात् सर्वभूतरिचः सामानि जज्ञिरे छन्दागुंषि जज्ञिरे तस्माद्यजुस्तस्मादजायत तस्माद्दशवा अजायन्त ये केचोभयाद्दतः गावो हजज्ञिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः क्षिप्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिषयश्च ये यत्पुरुषं व्यददुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः
ऊरुतदस्य यद्वैश्यः पदिभ्यां गुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशिष्णोर्द्योः समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा जज्ञमतन्वत वसन्तोषाशीदाज्यं ग्रीष्म इदमः शरद्भविः सप्तास्यासन् परिधयस्त्रिः सप्तशमिधः कृताः देवा यदज्ञन्तन्वान अबध्नन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथम न्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अदिभ्यः संभृतः पृथिव्यैरसास्य विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमे ते तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमदित्यवर्णन्तमसः परस्तात् तमेव विदित्वा ते मृत्युमेति नान्यः पन्था विद्यते अनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवना निविश्वाजो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् यस्त्वेवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे श्रीश्चते लक्ष्मीशपत्न्यां बहोरात्रि पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निघाणमुमैखाण सर्वलोकं मैखाण हरिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतस्पृत्वात्यतिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोष्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदेत्पुरुषः पादोषेहा भवत्पुनः ततो विक्वं व्यक्रामत्सासनान्नशने अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अत्यर्च्यत पश्चात् भूमिमथो पुरः तस्मादज्ञात् सर्वभूतः संभृतं पृखदाज्यं पशुश्चाश्चक्रे वायव्यानारण्याग्राम्याश्च ये तस्मादज्ञात् सर्वभूतरिचः सामानि जज्ञिरे छन्दागुंषि जज्ञिरे तस्माद्यजुस्तस्मादजायत तस्माद्दशवा अजायन्त ये केचोभयाद्दतः गावो हजज्ञिरे तस्मात् जाता अजावयः
तं यज्ञं बर्हिः क्षिप्रक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिषयश्च ये यत्पुरुखं व्यददुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहुः किमुरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीद्बाहुराजन्यः कृतः ऊरुतदस्य यद्वैश्यः पदिभ्यां गुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशिष्णोर्द्योः समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तोषासीदाज्यं ग्रीष्म इदमः शरद्भविः सप्तास्यासन् परिधयस्त्रिः सप्तशमिधः कृताः देवा यज्ञन्तन्वान अबध्नन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथम न्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अदिभ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमे ते तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमदित्यवर्णं तमसः परस्तात् तमेव विदित्वा ते मृत्युमेति नान्यः पन्था विद्यते अनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवना निविश्वाजो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् यस्त्वेवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे श्रीस्यते लक्ष्मीशपत्न्यां बहुरात्रि पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निघाणमुमैखाण सर्वलोकं मैखाण हरिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतस्पृत्वात्यतिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोश्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदेत्पुरुषः पादोषेहा भवत्पुनः ततो विक्वं व्यक्रामत्सासनान्नशने अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्मादज्ञात् सर्वभूतः संभृतं पृखदाज्यम्
पशुश्चाश्चक्रे वायव्या नारण्याग्राम्याश्च ये तस्मादज्ञात् सर्वहुतरिचः सामानि जज्ञिरे छन्दागुंषि जज्ञिरे तस्माद्यजुस्तस्मादजायत तस्माद्दशवा अजायन्त ये केचोभयाद्दतः गावो हजज्ञिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः क्षिप्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखयश्च ये यत्पुरुखं व्यददुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीद्बाहुराजन्यः कृतः ऊरुतदस्य यद्वैश्यः पदिभ्यां गुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशिष्णोर्द्योः समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविषा जज्ञमतन्वत वसन्तोषासीदाज्यं ग्रीष्म इदमः शरद्भविः सप्तास्यासन् परिधयस्त्रिः सप्तशमिधः कृताः देवा यज्ञन्तन्वान अबध्नन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथम न्यासन्न तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अदिव्यः संभृतः पृथिव्यैरसास्य विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमे ते तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमदित्यवर्णन्तमसः परस्तात् तमेव विदित्वा ते मृत्युमेति नान्यः पन्था विद्यते अनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवना निविश्वाजो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् यस्त्वेवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे श्रीशते लक्ष्मीशपत्न्यां बहोरात्रि पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निघाणमुमैखाण सर्वलोकं मैखाण हरिः ओम्।